सन्त्यः गतैर्माणिक्यत्वं गगनमणिभिः गतैर्माणिक्यत्वं गगनमणिभिः गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् सान्द्रघटितं सान्द्रघटितं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमम् किरीटं ते हैमं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः हिमगिरिसुते कीर्तयति यः हिमगिरिसुते कीर्तयति यः किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया सनीडे यच्छाय सनीडे यच्छाय क्षुरनशबलं चन्द्रशकलम् क्षुरणशबलं चन्द्रशकलं क्षुरणशबलं चन्द्रशकलम् सनीडे यच्छाया क्षुरनशबलं चन्द्रशकलम् अनीडे यच्छायाच्छुरणशबलं चन्द्रशकलम् तनीडे यच्छायाच्छुरणशबलं चन्द्रशकलम् धनुःशौनासीरम् धानुःशौनासीरं धानुःशौनासीरं किमिति न निबध्नाति धिषणा किमिति न निबध्नाति धिषणा किमिति न निबध्नाति धिषणा धनुःशौनासीरं किमिति न निबध्नाति धिषणा धानुःशौनासीरं किमिति न निबध्नाति धिषणा धानुःशौनासीरं किमिति न निबध्नाति धिषणा गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरनशबलं चन्द्रशकलं धनुःशौनासीरं किमिति निबध्नाति धिषणाम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धानुःशौनासीरं किमिति न निबध्नाति धिषणम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धानुःशौनासीरं किमिति न निबध्नाति धिषणम् धुनोतु ध्वान्तन्नस्तुलित धुनोतु ध्वान्तन्नस्तुलित धुनोतु ध्वान्तन्नस्तुलित दलितेन्दीवरवनम् दलितेन्दीवरवनं दलितेन्दीवरवनं धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनम् धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनं धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णम् घनस्निग्धश्लक्ष्णं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बन्तव शिवे चिकुरनिकुरम्बन्तव शिवे चिकुरनिकुरम्बन्तव शिवे घनस्निग्धश्लक्ष्णम् निकुरम्बन्तव शिवे घनस्निग्धश्लक्ष्णं चिकुरनिकुरम्बन्तव शिवे घनस्निग्धश्लक्ष्णं चिकुरनिकुरम्बन्तव शिवे यदीयं सौरभ्यम् यदीयं सौरभ्यं यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो सहजमुपलब्धुं सुमनसो सहजमुपलब्धुं सुमनसो
यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये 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 बलमथनवाणी विटपिना बलमथनवाटी विटपिना बलमथनवाटी विटपिना वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिना वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिना वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिना धुनोतुध्वान्तन्नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरुम्बन्तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिना धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिना धुनोतु ध्वान्तन्नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लक्ष्णं चिकुरनिकुरम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिना तुनोतु क्षेमं तनोतु क्षेमं तनोतु क्षेमं तनोतु क्षेमं नस्तव वदन सौन्दर्यलहरे नस्तव वदन सौन्दर्यलहरी नस्तव वदन सौन्दर्यलहरी तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरे तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवाह स्तोत्रः सरणिरिव परिवाह स्रोतः सरणिव परिवाह परिवाह स्रोतः सरणिरिव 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 परिवाह परिवाह स्रोतः सरणिरिव परिवाह स्रोतः सरणिरिव परिवाह स्रोतः सरणिरिव परिवाह स्रोतः सरणिरिव सीमन्तसरणिः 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 परिवाह स्रोतः सरणिरिव सीमन्तसरणिः परिवाह स्रोतः सरणिरिव सीमन्तसरणिः परिवाह स्रोतः सरणिरिव सीमन्तसरणिः तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी नस्तव तनोतु क्षेमन्नस्तव तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरम् वहन्ति सिन्दूरं वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरः प्रबलकबरी भारतिमिरः प्रबलकबरी भारतिमिरः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा
वहन्ती सिन्दूरं प्रबलकबरीभारतिमिरः वहन्ती सिन्दूरं प्रबलकबरीभारतिमिरः द्विषां वृन्दैर्बन्दीकृत द्विषां वृन्दैर्बन्दीकृत मिव नवीनार्ककिरणम् मिव नवीनार्ककिरणम् मिव नवीनार्ककिरणम् नवीनार्ककिरणम् मिव नवीनार्ककिरणम् मिव नवीनार्ककिमर्किरणम् बन्दीकृतमिव नवीनार्ककिरणम् सेपरेट नवीनार्ककिरणम् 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 Arka means Surya, Navi means new, means the rising sun ray actually. So bandikritamiva navinarka kiranam tanota kshemannastava vadana saundarya lahari harivasrota saraniriva simanta saranihi vahanti sinduram prabala kabari bharati miraha द्विषां वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरीं पारिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरः द्विषां वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् तनोतु क्षेमन्नस्तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्दूरं प्रबलकबरी भारतिमिरः द्विषां वृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्य दलिकलभ सश्रीभिरलकैः परीतन्ते वक्त्रं परिहसति पंकेरुह रुचिं दरस्मेरे यस्मिन् दशन रुचि किंजल्क रुचिरे सुगंधौ माद्यन्ति स्मर मधन चक्षुर मधुलिहाहा अराळैः स्वाभाव्याम् अराळैः स्वाभाव्य अराळैः स्वाभाव्य दरिकलभसश्रीभिरलकैः दलिकलभसश्रीभिरलकैः दलिकलभसश्रीभिरलकैः परीतन्ते वक्त्रम् परीतन्ते वक्त्रम् परीतन्ते वक्त्रम् परिहसति पंकेरुहरुचिम् परिहसति पंकेरुहरुचिम् परिहसति पंकेरुहरुचिम् परीतन्ते वक्त्रं परिहसति पंकेरुहरुचिम् पारीतन्ते वक्त्रं परिहसति पंकेरुहरुचिम् पारीतन्ते वक्त्रं परिहसति पंकेरुहरुचिम् दरस्मेरे यस्मिन् दारस्मेरे यस्मिन् दशनरुचि किंजल्करुचिरे दशनरुचि किंजल्करुचिरे दशनरुचि किंजल्करुचिरे दरस्मेरे यस्मिन् दशनरुचि किंजल्करुचिरे दारस्मेरे यस्मिन् दशनरुचि किंजल्करुचिरे दारस्मेरे यस्मिन् दशनरुचि किंजल्करुचिरे again दारस्मेरे यस्मिन् दशनरुचि किंजल्करुचिरे सुगंधौ माद्यन्ति स्मरमथन सुगंधो माद्यन्ति स्मरमथन सुगंधो माद्यन्ति स्मरमथन सुगंधो माद्यन्ति स्मरमथन चक्षुर्मधुलिहः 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 अराळैः स्वाभाव्या दलिकलभसश्रीभिरलकैः परीतन्ते वक्त्रं परिहसति पंकेरुहरुचिम्
दरस्मेरे यस्मिन् दशन रुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरमथन चक्षुर्मधुलिहः చేయండి आराळैः स्वाभाव्यादलिकलभसश्रीभिरलकैः पारीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम् दारस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरमथनचक्षुर्मधुलिहः आराळैः स्वाभाव्यादलिकलभसश्रीभिरलकैः पारीतं ते वक्त्रं परिहसति पङ्केरुहरुचिम् दारस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरमथन चक्षुर्मधुलिहः గుడ్ లలాటల్ లావణ్య ద్యుతి విమల మా భాతి తవ యత్ త్వదీయం తన్మన్యే మకుట ఘటితం చంద్ర శకలం విపర్యా సన్యాసా దుభయమపి సంభూయ చ మిథః సుధా లేపస్యూతిః పరిణమతి రాకా హిమకరః. ఇట్ ఇస్ అబౌట్ ద ఫోర్ హెడ్. లలాటల్లావణ్యద్యుతి విమల ललाटल्लावण्यद्युतिविमल ललाटल्लावण्यद्युतिविमल మా భాతి తవ యత్ मा भाति भयत् मा भाति तव यत् లలాటల్లావణ్యద్యుతి విమల మా భాతి తవ యత్ ललाटल्लावण्यद्युतिविमल मा भाति तव यत् ललाटल्लावण्यद्युतिविमल मा भाति तव यत् ద్వితీయం తన్మధ్యే మకుట ఘటితం द्वितीयं तन्मन्ये मकुटघटितं द्वितीयं तन्मन्ये मकुटघटितं చంద్రశకలం चन्द्रशकलं चन्द्रशकलं ద్వితీయం తన్మన్యే మకుట ఘటితం చంద్రశకలం द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं విపర్యా సన్యాసాదుభయమపి विपर्यासन्न्यासादुभयमपि विपर्यासन्न्यासादुभयमपि సంభూయ చ మిథః सम्भूय च मिथः सम्भूय च मिथः విపర్యా సన్యాసాదుభయమపి సంభూయ చ మిథః विपर्यासन्न्यासादुभयमपि सम्भूय च मिथः विपर्यासन्न्यासादुभयमपि सम्भूय च मिथः సుధాలేపస్యూతిః పరిణమతి सुधालेपस्यूतिः परिणमति सुधालेपस्यूतिः परिणमति రాకాహిమకరః राकाहिमकरः राकाहिमकरः సుధాలేపస్యూతిః పరిణమతి రాకాహిమకరః सुधालेपस्यूतिः परिणमति राकाहिमकरः सुधालेपस्यूतिः परिणमति राकाहिमकरः లలాటల్లావణ్యద్యుతి విమలమా భాతి తవ యత్ త్వదీయం తన్మన్యే మకుట ఘటితం చంద్రశకలం విపర్యా సన్యాసాముదుభయమపి సంభూయ చ మిథః సుధాలేపస్యూతిః పరిణమతి రాకాహిమకరః. ललाटल्लावण्यद्युतिविमलमा भाति तव यत् त्वदीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः ललाटल्लावण्यद्युतिविमलमा भाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं घटितं चन्द्रशकलं विपर्यासन्न्यासादुभयमपि सम्भूय च मिथः सुधालेपस्यूतिः परिणमति राकाहिमकरः भुवौ भुग्ने किञ्चित् भुवन भय
ध्रुवो भुग्ने किञ्चिद्भुवनभय ध्रुवो भुग्ने किञ्चिद्भुवनभय भङ्गव्यसनिने भङ्गव्यसनिनी भङ्गव्यसनिनी ध्रुवो भुग्ने किञ्चित् भुवन भय भङ्गव्यसनिने ध्रुवो भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनी ध्रुवो भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्याम् त्वदीये नेत्राभ्यां मधुकररुचिभ्यां त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धृतगुणं धृतगुणम् त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् ध्रुवो भुग्ने किञ्चित् भुवन भय भङ्गव्यसनिने त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् ध्रुवो भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् ध्रुवो भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकर धनुर्मन्ये सव्येतरकर धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः गृहीतं रतिपतेः गृहीतं रतिपतेः धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टा च स्थगयति प्रकोष्ठे मुष्टौ च स्थगयति प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे निगूढान्तरभूमे निगूढान्तरभूमे प्रकोष्ठे मुष्टा च स्थगयति निगूढान्तरमुमे प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरभूमे प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरभूमे ध्रुवौ भुग्ने किञ्चित् भुवन भय भङ्गव्यसनिने त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टा च स्थगयति निगूढान्तरमुमे ध्रुवो भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे ध्रुवो भुग्ने किञ्चिद्भुवनभयभङ्गव्यसनिनी त्वदीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणम् धनुर्मन्ये सव्येतरकर गृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरभूमे अहस्सूते सव्यन्तवनयन अहस्सूते सव्यन्तवनयन अहस्सूते सव्यन्तवनयन मक्कात्मकतया मर्कात्मकतया मर्कात्मकतया अहस्सूते सव्यन्तवनयन मर्कात्मकतया अहस्सूते सव्यन्तवनयन मर्कात्मकतया अहस्सूते सव्यन्तवनयन मर्कात्मकतया त्रियामां वामन्ते त्रियामा वामन्ते त्रियामा वामन्ते सुजत रजनीनायकतया
सृजति रजनीनायकतया सृजति रजनीनायकतया श्रियामा वामन्ते सृजति रजनीनायकतया त्रियामावामन्ते सृजति रजनीनायकतया त्रियामावामन्ते सृजति रजनीनायकतया तृतीया ते दुष्टिर् तृतीया ते तृतीया ते दृष्टिर् दरदलित हेमाम्बुजरुचिः दरदलितहेमाम्बुजरुचिः दरदलितहेमाम्बुजरुचिः द्वितीया ते दुष्टिर्दरदलित हेमाम्बुजरुचिः तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्याम् समाधत्ते सन्ध्याम् समाधत्ते सन्ध्याम् दिवसनिशरयोरन्तरचरीम् दिवसनिशरयोरन्तरचरी दिवसनिशरयोरन्तरचरी दिविसनिशरयोरन्तरचरीम् दिवसनिशरयोरन्तरचरीं दिवसनिशरयोरन्तरचरीं समाधत्ते सन्ध्याम् दिवसनिशरयोरन्तरचरीम् समाधत्ते सन्ध्यां दिवसनिशरयोरन्तरचरीं समाधत्ते सन्ध्यां दिवसनिशरयोरन्तरचरीम् आहस्सूते सव्यन्तवनयनमर्कात्मकतया क्रियामा वामन्ते सृजति रजनीनायकतया तृतीया ते दुष्टिर्दलदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्याम् दिवसनिशरयोरन्तरचरीम् अहस्सूते सव्यन्तवनयनमर्कात्मकतया त्रियामावामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशरयोरन्तरचरीम् अहस्सूते सव्यन्तवनयनमर्कात्मकतया त्रियामावामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिर्दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशरयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचि विशाला कल्याणी स्फुटरुचि विशाला कल्याणी स्फुटरुचि रुचिः अयोध्या कुवलयैः ओकेना एक्चुअल गा ओके विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधाराधारा किमपि कृपाधारा धारा किमपि कृपाधारा धारा किमपि मधुरा भोगवतिका मधुरा भोगवतिका मधुरा भोगवतिका कृपाधाराधारा किमपि मधुरा भोगवतिका कृपाधारा धारा किमपि किमपि मधुरा भोगवतिका कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते अभन्ति दृष्टिस्ते अभन्ति दृष्टिस्ते बहुनगर विस्तार विजया बहुनगर विस्तार विजय बहुनगर विस्तार विजय भवन्तत्तन्नाम व्यवहरण ध्रुवं तत्तन्नामव्यवहरण ध्रुवं तत्तन्नामव्यवहरण योग्या विजयते योग्या विजयते योग्या विजयते भवन्तत्तन्नाम व्यवहरण योग्या विजयते
ध्रुवन्तत्तन्नामव्यवहरणयोग्या विजयते ध्रुवन्तत्तन्नामव्यवहरणयोग्या विजयते विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवन्तत्तन्नाम योग्या विजयते विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजय ध्रुवन्तत्तन्नामव्यवहरणयोग्या विजयते विशाला कल्याणी स्फुटरुचिरयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजय ध्रुवन्तत्तन्नामव्यवहरणयोग्या विजयते कवीनां लास्ट श्लोकम कवीनां संदर्भस्तबक मकरंदैकरसिकं कटाक्ष व्याक्षेप भ्रमर कलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्या तव नवरसा स्वाद तरला वसूया संसर्गा दलिक नयनं किंचित दारुणम किंचित अरुणम स्लाइट रेड इन कलर कवीनां संदर्भस्तपकमकरन्दैकरसिकम् कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्ष व्याक्षेप भ्रमर कलभौ कटाक्षव्याक्षेपभ्रमरकलभौ कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् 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 कटाक्ष व्याक्षेप भ्रमर कलभौ कर्णयुगलम् कटाक्षव्याक्षेपभ्रमरकबलौ कलभौ कर्णयुगलम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमूचन्तौ दृष्ट्वा अमुञ्चन्तौ दृष्ट्वा अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरला तव नवरसास्वादतरल तव नवरसास्वादतरल नवरसास्वादतरला नवरसास्वादतरल नवरसास्वादतरल अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरला अमुञ्चन्तो दृष्ट्वा तव नवरसास्वादतरल अमुञ्चन्तो दृष्ट्वा तव नवरसास्वादतरल वसूया संसर्गादलिकनयनम् वसूया संसर्गादलिकनयनम् वसूया संसर्गादलिकनयनम् किञ्चिदरुणम् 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 वसूया संसर्गादलिकनयनं किञ्चिदरुणम् वसूया संसर्गादलिकनयनं किञ्चिदरुणम् वसूया संसर्गादलिकनयनं किञ्चिदरुणम् कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्ष व्याक्षेप भ्रमर कलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरणातरला वसूया संसर्गादलिकनयनं किञ्चिदरुणम् कवीनां सन्दर्भस्तबकमकरन्दैकरसिकम् कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम्
అముంచంతో దృష్ట్వా తవ నవరసాస్వాదతరళా వసూయా సంసర్గాదళికనయనం కించిదరుణం కవీనాం సందర్భస్తబకమకరందైకరసికం కటాక్ష వ్యాక్షేప భ్రమర కలభౌ కర్ణయుగళం అముంచంతో దృష్ట్వా తవ నవరసాస్వాదతరళా వసూయా సంసర్గాదళికనయనం కించిదరుణం. గతైర్మాణిక్యత్వం గగనమణిభిः సాంద్రఘటితం కిరీటం తే హైమం హిమగిరిసుతే కీర్తయతి యః స నీడే యచ్ఛాయాచ్ఛురనశబలం చంద్రశకలం ధనుషౌనాశీరం కిమితి నిబధ్నాతి ధిషణాం ధునోతుధ్వాంతన్నస్తులితదలితేందీవరవనం ఘనస్నిగ్ధశ్లక్ష్ణం చికురనికురుంబంతవ శివే యదీయం సౌరభ్యం సహజముపలబ్ధుం సుమనసో వసంత్యస్మిన్మన్యే వలమధనవాటీ విటపినాం తనోతక్షేమన్నస్తవ వదన సౌందర్యలహరీ హరివాహస్రోతః సరణివ సీమంతసరణిః వహంతి సింధూరం ప్రబలకబరీ భారతిమిరః ద్విషాం బృందైర్బందీకృతమివ నవీనార్కకిరణం అరాళైః స్వాభావ్యాదళికలభసశ్రీభిరలకైః హరితంతే వక్త్రం పరిహసతి పంకేరుహరుచిం ధరస్మేరే యస్మిన్ దశనరుచి కింజల్కరుచిరే సుగంధౌ మాజ్యంతి స్మరమధన చక్షుర్మధులిహః లలాటల్లావణ్యద్యుతి విమలమాభాతి తవ యత్ త్వదీయం తన్మన్యే మకుటఘటితం చంద్రశకలం విపర్యాసన్యాసాదుభయమపి సంభూయ చ మిథః సుధాలేపస్యూతిః పరిణమతిరాకాహిమకరః భువౌ భుగ్నే కించిత్ భువన భయభంగవ్యసనినే త్వదీయే నేత్రాభ్యాం మధుకర రుచిభ్యాం ధృతగుణం ధనుర్మన్యే సవ్యేతరకర గృహీతం రతిపతేః ప్రకోష్ఠే ముష్టాచ స్థగయతి నిగూఢాంతరముమే ఆసూతే సవ్యం తవ నయనమర్కాత్మకతయా తయామాతే సుజతి రజనీనాయకతయా తృతీయా తే దుష్టిర్దళదళిత హేమాంబుజరుచిః సమాధత్తే సంధ్యా దివస నిరసయో తంతరచరే విశాలా కళ్యాణి స్ఫుటరుచిరయోధ్యా కువలయైః కృపాధార కిమపి మధురా భోగవతికా అవంతి దృష్టిస్తే బహునగర విస్తార విజయా భవంతన్నామ వ్యవహరణ యోగ్యా విజయతే కవీనాం సందర్భస్తబకమకరందైకరసికం కటాక్ష వ్యాక్షేప భ్రమర కలభౌ కర్ణయుగళం అముంచంతౌ దృష్ట్వా తవ నవరసాస్వాదతరళా వసూయా సంసర్గాదళిక నయనం కించిదరుణం. ఓ